Shuklam Varadaram Vishnum Sashivartam Saturpujam Prasannavadanam Jyahe Sarva Vignobasantaye Krishnaya Vasudevaya Devaki Nandanaya Cha Nanda Gopa Kumaraya Govindaya Namo Namah Shri Gurubhyo Namah Om Shri Paramatmane Namah Atha Gita Dhyanam Om Pathaya Pradibodhitam Bhagavata Narayanena Swayam Vyasena Graditam Purana Munina Madhye Mahabharatam Advaitamrita Varshini Bhagavati Ashtadashadhyayini Ambatva Manusandadami Bhagavad Gita Bhavatveshini Namostute Vyasa Vishala Buddhe Pullara Vindya Yata Patra Netra Yenatvaja Bharata Taila Purnaha Prajvalito Jnanamaya Pradipaha Prapanna Parijataya Totravetaita Panaye Jnanamutraya Krishnaya Gitamrida Duhye Namaha Vasudevasutandevam Kamsachaduramardhanam Devaki Paramanandam Krishna Vande Jagadgurum Bhishma Drona Tata Jayatrata Jala Gandharini Lodpala Shalyagraghavati Kripena Vahani Karnena Vela Kula Ashwatthama Vikarna Gora Makara Duryodhana Vartini Sotirna Khalu Pandavai Prananadhi Kaivartas Keshavah Parasharya Vachas Sarojam Amalam Gita Gangotkatam Nanakyana Kakerasaram Harikata Sambodhana Bodhitam Loke Sajjana Shatpadai Raharah Kepiyamanam Udha Bhuyad Bharata Pankajam Kalimala Pradvam Sinasheyase Mukhan Karoti Vachalam Pangullangayate Girim Yatkripata Mahavande Paramananda Madhavam Gita Shastramidam Punyam Yappade Prayatav Puman Vishnu Padamavapnoti Vayashokadivarjitah Gita Dhyana Shilasya Prana Yama Parasya Cha Naivasantihi Papani Purva Janma Kritani Cha Malanir Mochanam Pumsam Jalasnanandine Dine Sakrdhi Gitaam Vasi Snyanam Sansara Malanashanam Gita Sugita Kartavya Himanjai Shastra Vistaraihi
या स्वयं पद्मनाभस्य मुखपद्माधिनिस्तुता भारतामृत सर्वस्वं विष्णुर्वक्त्राद्विनिस्तुतं गीता गङ्गोदगं पीत्वा पुनर्जन्मन विद्यते सर्वोपनिषदो गावः दोक्ता गोपालनन्दनः पार्थो वत्सस्तुधीर्भोक्ता दुग्धं गीतामृतं महत् एकं शास्त्रं देवकी पुत्रगीतम् एको देवो देवकी पुत्र एव एको मन्त्रस्य नामानि यानि कर्माप्येकं तस्य देवस्य सेवा शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनै योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् यं ब्रह्मा वरुणेन्द्र रुद्र मरुतः सुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः ध्यानावस्थिततत्कतेन मनसा पश्यन्ति यै योगिनः यस्यान्तन्न विदुश्रवासुरगणाः देवाय तस्मै नमः गीताध्यानं सम्पूर्णम् ॐ श्री परमात्मने नमः अथ प्रथमोऽध्यायः अर्जुनविषादयोगः धृतराष्ट्र उवाच धर्मक्षेत्रे गुरुक्षेत्रे समवेतायुयुत्सवः मामकाः पाण्डवाश्चैव किमकुर्वद सञ्जय सञ्जय उवाच दृष्ट्वा दुपाण्डवानीकं व्यूढं दुर्योधनस्तथा आचार्यमुपसङ्गम्य राजा वचनमब्रवीत् पश्यैस्तां पाण्डुपुत्राणाम् आचार्यमगतीचमो व्यूढान्द्रुपदपुत्रेण तव शिष्येण धीमता अत्र शूरा महेश्वासाः भीमार्जुनसमायुधि युयुधानो विराटश्च द्रुपदश्च महारथः दृष्टके दुःसेचेकितानः काशीराजश्च वीर्यवान् कुरुचित् कुन्तिभोजश्च शैव्यश्च नरपुङ्गवः युधामन्युश्च विक्रान्तः उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः अस्माकं तु विशिष्टाये तानि बोधत्
विजोतम नायक मम सैन्यश्च संश्याम संख्याथन्तान् प्रमीविमिते भवान् भीष्मश्च कर्णश्च कृपश्च समिधिं जयः अश्वद्धामा विकर्णश्च सौपदत्तिस्तथैव च अन्ये च बहवः शूराः मदर्थे तत्तजीविताः नानाशस्त्रप्रकरणाः सर्वे युद्धविशारथाः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्विधमेतेषां बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य यज्ञनयन् हर्षम् कुर्वन्तः पितामहः सिंहनादौ विनद्योच्चैः शङ्खं तद्मौ प्रधावान् तदशङ्काश्च वीर्यश्च प्रणवानकोपुकाः सहयैवाप्यहन्यन्त सशब्दस्तु मुलोऽभवत् तदस्वेधैर्हयैर्युक्ते महति स्यन्दति नेस्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्कौ प्रदद्मधुः मथुः पाञ्चजन्यं ऋषिकेशः देवदत्तं धनञ्जयः पौण्ड्रं तत्मौ महासङ्गं भीमकर्मा वृकोदरः अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोषमणिपुष्पगौ काश्यश्च परमेश्वासः शिखण्डी च महारथः दृष्टद्युम्नो विराटश्च सात्यकिश्च पराजितः द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहुः शङ्कातद्मुः पृथक् पृथक् सघोषोधादराष्ट्राणाम् हृदयानि व्यधारयत् नभश्च पृथिवीं चैव बलो व्यनुधा नाधयन्त् अथ व्यवस्थितान् दृष्ट्वा धातराष्ट्रान् कविध्वजः प्रवृते शस्त्रसंपादे धनुरुद्यम्य पाण्डवः ऋषिकेशं तथा वाक्यम् इथमाघमहीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापय मेच्युत यावदेतानिरीक्षेहं योद्धुः कामानवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् द्रणन
ಪ್ರಣಸಮುಚ್ಯತೆ ಯೋಸ್ತ್ಯ ಜ್ಯೋತ್ಸ್ಯಮಾನಾನ್ ವೇಷೇ ವೇಕ್ಷೇಹಂ ಯಯೇತೇತ್ರ ಸಮಾಗತಾಃ ಧಾರ್ತರಾಷ್ಟ್ರಸ್ಯ ದುರ್ಬುದ್ಧೇ ಯುದ್ಧೇ ಪ್ರಿಯಸಿ ಕೇಶವಃ ಸಂಜಯ ಉವಾಚ ಏವಮುಕ್ತೋ ಋಷಿಕೇಶಃ ಕುಟಾಕೇಶೇನ ಭಾರತ ಸೇನಯೋರುಭಯೋ ಮಧ್ಯೆ ಸ್ಥಾಪಯಿತ್ವಾ ರಥೋತ್ತಮಂ ಭೀಷ್ಮದ್ರೋಣಃ ಪ್ರಮುಖತಃ ಸರ್ವೇಷಾಂ ಚ ಮಹೀಷಿತಾನ್ ಉವಾಚ ಪಾರ್ಥವಶ್ಯೈತಾನ್ ಸಮವೇತಾನ್ ಗುರುನಿತಿ ತತ್ರ ವಶ್ಯಸ್ಥಿತಾನ್ ಪಾರ್ಥಃ ಪಿತೃನಥ ಪಿತಾಮಹಾನ್ ಆಚಾರ್ಯಾನಾದುಲಾನ್ ಭ್ರಾತೃನ್ ಪುತ್ರಾನ್ ಪೌತ್ರಾನ್ ಸಖೀಂಸ್ತಥಾ ಸ್ವಶುರಾನ್ ಸುಹೃದಶ್ಚೈವ ಸೇನಯೋರ್ಭಯೋರಪಿ ತಾನ್ ಸಮೀಕ್ಷ್ಯ ಸ ಕೌಂತೇಯಃ ಸರ್ವಾನ್ ಬಂಧೂನವಸ್ಥಿತಾನ್ ಕೃಪಯಾ ಪರಯಾ ವೇಷ್ಟಃ ವಿಶೀತಂತಿ ಮಮ ಬ್ರವೀತ್ ಅರ್ಜುನ ಉವಾಚ ದೃಷ್ಟಮೇ ವೇಮಂ ತ್ರಿಜನ್ ಕೃಷ್ಣ ಯುಯುತ್ಸುಂ ಸಮುಪಸ್ಥಿತಂ ಸೀದಂತಿ ಮಮ ಗಾತ್ರಾಣಿ ಉಪಂಚ ಪರಿಶುಷ್ಯತಿ ವೇಪದುಶ್ಚ ಶರೀರೇ ಮೇ ರೋಮಹರ್ಷಶ್ಚ ಜಾಯತೆ ಕಾಂತಿ ಕಾಂತಿವಂ ಸ್ನ ಸಂಸತೆ ಹಸ್ತಾ ತ್ವಚೈವ ಪರಿದಹ್ಯತೆ ನ ಚ ಶಕ್ನೋಮ್ಯವಸ್ಥಾತುಂ ಭ್ರವ ಭ್ರಮದೀವ ಚ ಮೇ ಮನಃ ನಿಮಿತ್ತಾನಿ ಚ ವಶ್ಯಾಮಿ ವಿಪರೀತಾನಿ ಕೇಶವ ನ ಚ ಶೇಯೋನು ವಶ್ಯಾಮಿ ಹತ್ವಾ ಸ್ವಜನಮಾಹವೇ ನ ಕಾಂಕ್ಷೇ ವಿಜಯಂ ಕೃಷ್ಣ ನ ಚ ರಾಜ್ಯಂ ಸುಖಾನಿ ಚ ಕಿನ್ನೋ ರಾಜೇನ ಗೋವಿಂದ ಕಿಂ ಭೋಗೈ ಜೀವಿತೇನ ವಾ ಯೇಷಾ ಮಧ್ಯೇ ಕಾಂಕ್ಷಿತನ್ನಃ ರಾಜ್ಯಂ ಭೋಗಾ ಸುಖಾನಿ ಚ ತೈಮೇ ವಸ್ಥಿತಾ ಯುದ್ಧಃ ಯುದ್ಧೇ ಪ್ರಾಣಾಸ್ತಸ್ತಕ್ತ್ವಾದ್ ಧನಾನಿ ಚ ಆಚಾರ್ಯ ಪಿತರಃ ಪುತ್ರಾಃ ತಥೈವ ಚ ಪಿತಾಮಹಾಃ ಮಾದುಲಾ ಶ್ವಶುರಾಃ ಪೌತ್ರಾಃ ಶ್ಯಾಲಾ ಸಂಪಂತಿನಸ್ತಥಾ ಏಧಾನ ಹಂತುಮಿಚ್ಛಾಮಿ ಯದೋಪಿ ಮಧುಸೂದನ ಅಭಿತ್ರೈಲೋಕ್ಯ ರಾಜ್ಯಸ್ಯ ಕೇತೋ ಕಿಂ ಕಿನ್ನು ಮಹೀ ಕೃತೆ ನಿಹತ್ಯ ಧಾರ್ತರಾಷ್ಟ್ರಾನ್ನಃ ಕಾ ಪ್ರೀತಿ ಸ್ಯಾ ಜನಾರ್ದನ ಪಾಪಮೇವಾಶ್ರಯೇ ತಸ್ಮಾನ್ ಅದ್ವೈತಾನಾಥತಾಯಿನಃ ತಸ್ಮಾನಾಥ ವಯಂ ಹಂತುಂ
मित्रत्तुरोहे च बाधकम् कदङ्गचेन्येन अस्माभिः पापातस्मान्निवर्तितुम् कुलक्षयकृतं दोषम् प्रवश्यन् विर्जनार्थन कुलक्षये प्रणश्यन्ति कुलधर्मा सनातनाः धर्मे नष्टे कुलं कृत्स्नम् अधर्मोऽभिभवत्युत अधर्माभिभवा कृष्ण रुदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टाशु वाष्णेय जाहते वर्णसंकरः संकरो नरकायैव कुलज्ञानाकुलस्य च पदन्ति पितरो येषां लुप्तपिण्डोदकक्रियाः दोषैरेदैः कुलज्ञानां वर्णसंकरकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः उत्सन्नकुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वा नियतौ वासः भवदीत्यनुशुश्रुम अहो बदमहत्पापं कर्तुव्यवसिथा वयं यत्राज्यसु सुखलोभेन हन्तुं स्वजनमुद्यताः यदि मामप्रतीकारम् अशस्त्रम् अशस्त्रं शस्त्र आणयः दार्द्रराष्ट्रारणे हन्युः तन्मे क्षेमतरं भवेत् सञ्जय उवाच एवमुक्त्वार्जुनः सङ्ख्ये रथोपस्थ उपाविशत् विसृज्य सशरञ्चाभं लोकसै लोकसौ विघ्नमानसः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायै योगशास्त्रे श्रीकृष्णार्जुनसंवादे श्री अर्जुनविषादयोगो नाम प्रथमोऽध्यायः ॐ श्री परमात्मने नमः अथ द्वितीयोऽध्यायः साङ्ख्ययोगः सञ्जय उवाच तन्तथा कृपया विष्टम् अश्रुपूर्णाकुले क्षणम् विशीतन्तमिदौ वाक्यम् उवाच मधुसूदनः श्रीभगवानुवाच उदस्त्वा कश्मलमिदम् विषमे समुपस्थितम् अनार्यजूष्टमस्वर्ग्यम् अकीर्तिकरमर्जुन क्लैप्यं मा स्मघमः पार्थ नैतत्त्वय्युभत्यते क्षुत्रं हृदय दौर्बल्यम् त्यक्त्वोदिष्टपरन्तप अर्जुन उवाच कथं भीष्ममकं सङ्ख्ये द्रोणं च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजार्हावलिसूदन गुरुनः त्वा हि महानुभावा
ಕ್ಷೇಯೋ ಭೋಕ್ತುಂ ವೈಕ್ಷ್ಯಮ ವಿಹಲೋಕೇ ಅತ್ವಾರ್ಥಕಾಮಾಂಸು ಗುರುನಿಹೈವ ಪುಂಜೀಯ ಭೋಗಾನ್ ರುಧಿರ ಪ್ರದಿಕ್ರಾನ್ ನ ಚೈತತ್ ವಿತ್ಮ ಕದರಂದೋ ಕರಿಯಹ ಯದ್ವಾ ಜಯೇಮ ಯದಿ ವಾನೋ ಜಯೇಯುಃ ಯಾನೇವ ಹತ್ವಾ ನ ಜಿಜೀವಿಷಾಮಹ ದೇವಸ್ಥಿತಾದ ಪ್ರಮುಖೇ ಧಾರ್ತರಾಷ್ಟ್ರಾಃ ಕಾರ್ಪಣ್ಯದೋಷೋ ಭಗತಃ ಸ್ವಭಾವಃ ಪೃಚ್ಛಾಮಿ ತ್ವಾಂ ಧರ್ಮಸಂಮೂಢಚೇತಾ ಚೇತಾಃ ಯತ್ ಶ್ರೇಯಶಾ ನಿಶ್ಚಿತಂ ಬ್ರೂಹಿ ತನ್ಮೇ ಶಿಷ್ಯಸ್ದೇಹಂ ಶಾಧಿಮಾನ್ ತ್ವಾಂ ಪ್ರಪನ್ನಂ ನ ಹಿ ಪ್ರಪಶ್ಯಾಮಿ ಮಮಾಭನು ಯಚ್ಚೋಹಮುಚ್ಚೋಷಮಿಂದ್ರಿಯಾಣ ಅವಾಪ್ಯ ಭೂಮಾ ವಸಪತ್ ವಸಪದ್ನಮೃತ್ತಂ ರಾಜ್ಯಂ ಸುರಾಣಾಮಪಿ ಚಾಧಿಪತ್ಯಂ ಸಂಜಯ ಉವಾಚ ಏವಮುಕ್ತ್ವಾ ಋಷಿಕೇಶಂ ಕುಟಾಕೇಶೇನ ಕೇಶ ಪರಂತಪ ನಯೋಧ್ಯ ಇತಿ ಗೋವಿಂದಂ ಉತ್ವಾ ತುಷ್ಣೀಂ ಅಭೂವಃ ತಮೋವಾ ಋಷಿಕೇಶಃ ಪ್ರಸನ್ನಿವ ಭಾರತ ಯೇನ ಯೋರ್ಭಯೋ ಮಧ್ಯೆ ವಿಶೀತಂತಮಿದೌ ವಚಃ ಶ್ರೀ ಭಗವಾನುವಾಚ ಅಶೋಚಾನನ್ವಶೋಚಸ್ತ್ವಂ ಪ್ರಜ್ಞಾ ಪ್ರಜ್ಞಾವಾತಾಂಶ್ವಭಾಷಚೆ ಕಥಾ ಸುನಕದಾಶೂಶ್ಚ ನಾನುಶೋಚಂತಿ ಪಂಡಿತಾಃ ತತ್ವೇವಾಹೌ ತತ್ವೇವಾಹಂ ಜಾದುನಾಸಂ ತತ್ವನ್ನೇ ಮೇ ಜನಾಧಿಪಾಃ ನ ಚೈವ ನ ಭವಿಷ್ಯಾಮಹ ಸರ್ವೇ ವಯಮತಃ ಪರಂ ದೇಹಿನೋಷ್ಮಿನ್ ಯದಾ ದೇಹೋ ಕೌಮಾರೈ ಯೌವನಂ ಜರಾ ತಥಾ ದೇಹಾಂತರ ಪ್ರಾಪ್ತಿಃ ವೀರಸ್ತತ್ರ ನ ಮುಹ್ಯತಿ ಮಾತ್ರಾ ಸಭರ್ಷಾಸ್ತು ಪೌತೇಯ ಸೀತೋಷ್ಣ ಸುಖ ದುಃಖದಾಃ ಆಗಮಾಭಾಯಿತೋ ನಿತ್ಯಾಃ ತಾಂ ಸ್ಥಿತಿಕ್ಷಸ್ವ ಭಾರತ ಯಂ ಹಿ ನವ್ಯಯತ ಯತ್ಯೇತೇ ಪುರುಷಂ ಪುರುಷಶಭ ಸಮಧು ಸುಖಂ ಧೀರಂ ಸೋಮೃದತ್ವಾಯ ಕಲ್ಪತೆ ನಾಸದೋ ವಿಚ್ಯತೆ ಭಾವಃ ನಾಭಾವೋ ವಿಚ್ಯತೆ ಸತಃ ಉಭಯೋರವಿ ದೃಷ್ಟೋಂತಃ ತ್ವನಯೋ ತತ್ವದರ್ಶಿನ್ಭಿಃ ಅವಿನಾಶಿತು ತದ್ವಿದ್ಧಿ ಯೇನ ಸರ್ವಮಿದಂ ತತಂ ವಿನಾಶಮವ್ಯಯಶ್ಯಾಸ್ಯ ನ ಕಶ್ಚಿತ್ ಕರ್ತುಮರ್ಹಸಿ ಅಂತವಂತ ಇಮೇ ದೇಹಾಃ ನಿತ್ಯಸ್ಯೋಕ್ತಾಃ ಶರೀರಣಃ ಅನಾಶಿನೋ ಭ್ರಮೇಯಸ್ಯ ತಸ್ಮಾದ್ಯುತ್ಯಸ್ವ ಭಾರತ ಯಯೇನೌ ವೇತಿ ಹಂತಾರಂ ಯಶ್ಚೈನಂ ಮನ್ಯತೆ ಕಥಂ ಉಭೌ ದೌನ ಬಿಜಾನೀತಃ ನಾಯಂ ಹಂತಿ ನ ಹನ್ಯತೆ ನ ಜಾಯತೆ ವಿಯತೆ ವಾ ಕಥಾಚಿತ್ ನಾಯಂ ಭೂತ್ವಾ ಭವ ವಿಧಾವಾನ್
भूय है अजो नित्य शाश्वतोऽयं पुराणः न हन्यते हन्यमाने शरीरे वेदाविनाशिनं नित्यं येन मज्जव्ययम् कथं स पुरुषः पार्थ कङ्गादयति हन्तिकम् पासांसि जीर्णानि यथा विहाय नवानि गृह्णानि नरोपराणि तथा शरीराणि विहाय जीर्णानि यद्यानि सय्याधिनपातिके देहि नैनं चिन्तन् शस्त्राणि नैनं दत्ति भावगः न चैनं क्लेथयत्यापः न शोषयति मारुतः अच्चेत्योयमदाप्योऽयम् अक्लेत्योषो शोष्य एव च नित्यः सर्वकदस्थाणुः अचलोऽयं सनातनः अव्यक्तोऽयमचिद्योऽयम् अविकार्योऽयमुच्यते तस्मादेव विदित्वैनं नानुशोचितुमर्हसि अथ चैनं नित्यजातम् नित्यौ वा मन्यसे वृथम् तथापि त्वं महाभावो नैवं शोचितुमर्हसि जातस्य हि ध्रुवो मृदुयुः ध्रुवं जन्म मृदस्य च तस्मादपरिहार्योऽर्थे न त्वं शोचितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तमद्यानि भारत अव्यक्तनिधनान्येव तत्र का परिदेवना देहि नित्यमवत्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोषितुमर्हसि स्वधर्मभि सापेक्ष्य न विकर्मितुमर्हसि धर्मार्थी युद्धार्चरेयोज्ञतु क्षत्रियस्य विद्यते यत्रुच्यातोपन्नं सर्वकन्वा वारमावृतं सखिनक्षत्रिया पार्थ लभन्ते युद्धमीतृशम् अथ चेत्त्वमिमं धर्म्यं सङ्क्रामं न करिष्यसि तत्स्वधर्मं कीर्तिञ्च हित्वा पापमवाप्स्यसि अकीर्तिञ्चायि भूतानि कथयिष्यन्ति ते पदां सम्भवाविधस्य चागीतिः मरणात् गिरिच्यते भयाद्रणात् परतं मंस्यन्ते त्वामहारथाः येषां च त्वं बहुवतः भूत्वा याससि लाघवम् अवाच्य वादांश्च बहु वदिष्यन्ति तवाहिताः नितन्तस्तव सामर्थ्यं ततो दुःखतरन्नु किं हतो वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्ष्यसे महि तस्मादुद्दिष्ट कौन्तेय युद्धाय कृतनिश्चयः सुखदुःखे समे कृत्वा लाभालाभौ जया जयौ ततो युद्धाय युज्यस्व नैवं पापमवाप्स्यसि
एषा देविहिता सांख्ये बुद्धिर्योगे द्विमां शृणु बुद्ध्या युक्तो यया पार्थ कर्मबन्धं प्रहस्यसि नेहा विक्रम विक्रमनानुष्टि न शोस्ति प्रत्यवायो न विद्यते स्वल्भमप्यस्य धर्मस्य त्रायते मगतो भयात् व्यवसायात्मिका बुद्धिः एकेह गुरुनन्दन बहु शाखायुयन्ताश्च बुद्धयोस्व्यवसायिनां यामि मां पुष्पिता वासं प्रवतन्त्यभिभश्चितः वेदवाधरथा पार्थ नान्यथास्थीति बाधिनः कामात्मानसस्वर्गपराः जन्मकर्मफलाप्रदां क्रियाविषेभ विशेषभवहुलान् भोगैश्वर्यसर्यगतिं प्रति भोगैश्वर्यप्रसक्तानां त्यावहृतचेतसा दया प्रभृतचेतसा व्यवसायामिता बुद्धिः समाधौ न विधीयते त्रैगुण्यविषया वेदाः निःस्त्रैगुण्यो भवार्जुन निःस्वन्भो नित्यसत् स्वस्थः निर्भोगक्षेम आत्मवान् यावानर्थवुहत्याने उदप्यापाने यावानर्थ उदप्पाने सर्वदर्शं प्लु तोतके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानकः कर्मण्येवाधिकारस्ते माफलेषु कदाचन मा कर्मफलचेदुद्भूः मा ते सङ्कोस्त्वकर्मणि योगस्तः कुरु कर्माणि सङ्कं त्यक्त्वा धनञ्जय सिद्धस्त्यो समयो भूत्वा समत्वयोग उच्यते पूरेण हरवं कर्म बुद्धियो योगात् धनञ्जय बुद्धौ श्रणमन्विच कृपणाः फलहेतवः बुद्धियुक्तो जातिः उभे सुकृद दुष्कृते तस्माद्योगाय युज्यस्व योगः कर्म सुकौशलम् कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्धविनिर्मुक्ताः पदं गच्छन्त्य नामयम् यथा ते मोहकलितं बुद्धिर्व्यतित दृश्यति तथा कन्तासि निर्वेदं श्रेतव्यस्य सुधस्य च सुधिविप्रपन्नाथे यथा स्थापस्ति निश्चला समाधावसला बुद्धिः तथा योगममाप्स्यसि अर्जुन उवाच सिद्धप्रज्ञस्य का भाषा समाधिस्तस्य केशव स्थितदि किं प्रभाषेत किमाशीद वरजेत किम्
श्री भगवानुवाच प्रजहाति यथा कामान् सर्वान् पार्थ मनोकथान् आत्मन्येवान् वात्मना दुष्टः स्थितप्रज्ञस्ततोद्युतः तोच्यते दुःखेष्वनुद्विग्नमनाः दुःखेषुखेतस्पृहः वितरापयक्रोधः स्थितदीर्मुनिरुच्यते यः सर्वत्रानभिस्नेहः तत्तत्प्राप्य शुभम् शुभाशुभम् नाभिनन्दति नन्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यथा संहरते चायम् कूर्मोकादीव सर्वशः इन्द्रियार्धेभ्यः तस्य प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्जं रशोभ्यस्य परं दृष्ट्वा निवर्तते यततो ह्यपि कौन्तेय पुरुषस्य बिभर्षितः इन्द्रियाणि प्रमादीनि हरन्ति प्रसम्भं मनः तानि सर्वाणि संयम्य युक्त आसीद मत्परः वशे यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान् पुंसः संकस्ते शुभजायते साङ्गा सञ्जायते कामः कामात् क्रोधो विजायते क्रोधान् भवति सम्मोहः सम्मोहात् स्मृतिविप्रवः स्मृतिभ्रंशाद्बुद्धिनाशः बुद्धिनाशात् प्रणश्यति रागद्वेषवियुक्तैस्तु विषयानिन्द्रियैश्चरन् आत्मवश्यैर्विदो यात्मा प्रसादमधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेदसो यशु बुद्धिस्पर्श पर्यवशिष्टते नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चाभवाय दशान्तिः अशान्तस्य पुदःसुखम् इन्द्रियाणं हि चरतां यन्मनो तु विधीयते तस्य हरति प्रज्ञां वायुर्नाम वाम्भसि तस्मात् यस्य महाभावो निगृहीतानि सर्वशः इन्द्रियार्धेभ्यः तस्य प्रज्ञा प्रतिष्ठिता या निशा सर्वभूतानां तस्यां जागर्ति संयमि यस्या जागृति भूतानि सा निशा पश्यतो मुनेः आपूर्यमाणामचलः प्रदिष्टं समुद्रमापः प्रविशन्ति यत्वत् तत्त्वत् कामायं प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामकामी
विहाय कामान् सर्वय सर्वान् मां शरति निःस्पृहः निर्ममो निरहंकारः स शान्तिमधिगच्छति एषा बृहा ब्राह्मी स्थिनिः पार्थ नैनां प्राप्य विमुह्यति स्थितिस्त्वास्यामन्थकालेऽपि ब्रह्म निर्वाणमृच्छति ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायै योगशास्त्रे श्रीकृष्णार्जुनसंवादे साङ्ख्ययोगः साङ्ख्ययोगो नाम द्वितीयोऽध्यायः ॐ श्रीपरमात्मने नमः अथ तृतीयोऽध्यायः कर्मयोगः अर्जुन उवाच ज्ञायसि चेत् कर्मणस्ते मथा बुद्धिर्जनार्दन तत्किं कर्मणि कोरे मां नियोजयसि केशव स्यामिश्रेण ववाक्येन बुद्धिं मोहय जीव मे तथेकौवगनिश्चित्य येन श्रेयोऽहमाप्नुयां श्रीभगवानुवाच योगेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नः ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिना न कर्मणां नारम्भात् नैष्कर्म्यं पुरुषोष्णुते न च संयसनादेव सिद्धिं समधिगच्छति न हि कश्चिन्क्षणमपि जातु निश्चश्च कर्मकृत् कार्यते ह्यवशस्कर्म सर्वप्रकृतिजैर्गुणैर्गुणः कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरन् इन्द्रियाङ्गाग्रिमूढात्मा मिथ्याचारसमुच्यते यस्त्रिविन्द्रियाणि मनसा नियम्यारव देजुन कर्मेन्द्रियैः कर्मयोगम् असक्तः स विशिष्यते नियतं कुरु कर्मत्वं कर्मजायो ह्य कर्मणः शरीरयात्राभिचते न प्रसिद्ध्येद कर्मणः यज्ञार्थात् कर्मणो यत्र लोकेयं कर्म बन्धनः तदार्थं कर्म कौतेय मुक्तसक्तः समाचर सहयङ्ग्यः पर प्रजा सृष्ट्वा पुरोश्वासः प्रजापतिः अनेन प्रसविष्यत्वम् एषवोऽस्विष्टकामदुपे वेदान् भावा भावयता तेन देवे वा भावयन्तु वः परस्परं भावयन्तः श्रेयः परमवाप्स्यतः इष्टान् भोगान् हि वो देवाः दास्यन्ते यज्ञभाविताः सैतन्तान् प्रधायेयः यो भुङ्क्ते स्नेन एव सः यज्ञशिष्टाशिनः सन्तः उच्यन्ते सर्वकीर्भिषैः भुञ्जते ते स्वकं पापाः ये पचन्त्यात्मकारणात् अन्नाद्भवति भूतानि
अर्जन्यातन्न संभवः यज्ञाधभवत् यज्ञाधभवति पञ्चन्यः पर्जन्यः यज्ञः कर्म समुद्भवः कर्म ब्रह्मौ भवं भवौ विद्धि ब्रह्माक्षरमुद्भवं तस्मात् स्वर्गदं ब्रह्म सर्वगदं धर्म नित्यैर्यज्ञे प्रतिष्ठितम् एवं प्रवर्तितं चक्रं नानुवर्त्यक्तिह यः अघायुरीन्द्रिया रामः मोघं पार्थ स जीवति यस्त्वान्मरतिरेव स्याद् आत्मतृप्तश्च मानवः आत्मन्येव च सन्तुष्टः तस्य कार्यं न विद्यते नैव तस्य कृते नार्थः नात्रिते नेह कश्चन न चाश्य सर्वभूतेषु कश्चिन्धर्तव्य आश्रयः तस्माद् सक्तः सततं कार्यं कर्म समाचर असक्तो ह्यचरन् कर्म परमाप्नोति पुरुषः कर्मणैव हि संसिद्धिम् आस्थिताञ्जनकाथयः लोघसङ्ग्रहमेवापि सम्पश्यन् कर्तुमर्हसि यत्यदाचरति श्रेष्ठः तत्तथेवेदरोचनः स यत् प्रमाणं कुरुते लोकस्तदनुवर्तते न मे पार्थास्ति कर्तव्यं स्त्रीषु लोकेषु किञ्चन तानवाप्तमवाप्तव्यं वर्तयेव च कर्मसि यदि ह्ययन्न वर्तेयं जातुकर्मण्य तन्त्रितः मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः उत्सीदेयुरिमे लोकाः न कर्यां कर्म चेतहं शङ्करस्य च कर्ता स्याम् उपहन्यामि माः प्रजाः सत्ता कर्मण्य विद्मांसः यथा कुर्वन्ति भारत गुर्यान् विद्वांस्तथा सक्तः चिकीर्षुर्लोकसङ्ग्रहम् न बुद्धिभेदञ्च जनये अन्यानां कर्मसङ्खिनां जोषये स्वर्गर्माणि युक्तः समाचरन् प्रकृतेः क्रियमाणानि गुणैकर्माणि सर्वशः अहङ्कारविमूढात्मा कर्ताहमिति मन्यते तत्त्वविद्धूमहाभाहो गुणकर्मविभागयोः गुणागुणेषु वर्तन्ते इति मत्वा न सञ्चते प्रकृतेर्गुणसम्मूढाः सज्जन्ते गुणकर्मषु नानाकृष्णविदो मत्सान् कृत्स्नभिन्नविचादये मयि सर्वाणि कर्माणि सञ्जस्यान्त्यात्मचेदसा निराशीनिर्ममो भूत्वा यच्चैस्वानिगतज्वरा तज्वरः ये मे मदमिदं नित्यम् अनुष्ठिष्ठति मानवाः श्रद्धाबन्धून् सूयन्तः उच्यन्ते तेऽपि कर्मभिः ये सूयन्तः नानुतिष्ठन्ति मे मतं सर्वज्ञानविमूढांस्तान् विद्धि नष्टान चेतसः सदृशं चेष्टते स्वस्याः
ప్రకృతిర్జానవానపి ప్రకృతియాంతి భూతాని విగ్రహైకిం కరిష్యతి ఇంద్రియేంద్రియస్యార్థే రాగద్వేషో విష్వ్యవస్థితౌ దయోర్నవశమాచేత్వచమాస్యే తౌర్యస్య పరిపంథితౌ శ్రేయాన్ స్వధర్మో విగుణః పరధర్మా స్వనిష్ఠితాన్ స్వధర్మే నిగణం శ్రేయః పరధర్మోభయావహాః అర్జున ఉవాచ అథ కేన ప్రయుక్తోయం పాపంచరతి పురుషః అనిచ్చన్నభివాష్ణేయ బలాధివది యోచితః శ్రీభగవానువాచ కామయేష క్రోధయేషః రాజో గుణసముద్భవః మహాశనో మహాపాప్మా విద్యేమిహ వైరిణం ధూమేనావ్రియతే వహ్నిః యథాదర్శో మలేన చ యథోల్బేనావృతే గర్భః తథా దేవే తేనేతమావృతం ఆవృతజ్ఞానమేతేన జ్ఞానేనిదో నిత్యవైరిణా వైరిణా కామరూపేణ కౌంతేయ దుష్పూరేణానలేన చే ఇంద్రియాణి మనోబుద్ధిః అస్యాతిష్టానముచ్యతే ఏథైర్నివిమోహయత్యేషః జ్ఞానమావృత్య దేహినం తస్మాత్వమింద్రియాణ్యాదౌ నియస్య భరదర్శభ ఆత్మానం ప్రజహి ఏనం జ్ఞానవిజ్ఞాననాశనం ఇంద్రియాణి పరాణ్యాహుః ఇంద్రియేభ్యః పరం మనః మనసస్తు పురా బుద్ధిః యో బుద్ధిః పరదస్తు సః ఏవం బుద్ధే పరం బుద్ధ్వా సంస్థప్యాత్మానమాత్మనా జహి శత్రుం మహాభావు కామరూపం దురాసదం. ఓం తత్సతితి శ్రీమద్భగవద్గీతాసు ఉపనిషత్సు బ్రహ్మ విద్యాయై యోగశాస్త్రే శ్రీకృష్ణ అర్జున సంవాదే కర్మయోగో నామ తృతీయోధ్యాయః. సర్వం కృష్ణార్పణమస్తు.